नाथारङ्गविद्यानां नेत्रिमभास्महे नमो गुरुभ्यः श्रीमद्य परमेभ्यो नमो नमः नमो गुरुभ्यः सर्वेभ्यः श्रीदादिभ्यो नमो नमः नमो गणेशस्मै नारायणो भवे मीनसते समाभक्त्या स्वप्नं हरिवरं कृतम् भारद्वाजगोत्रं भवे प्रद्वन्द्वज्ञानं वेदान्ते हृदाचरं वेदान्तमंशोर्गं मानावन्द्रहस्यगोदरं नारायणोपासकं योगानन्दपदार्कदेशमहं योगेन्द्रवद्यं वदे मन्त्रणाथपरमार्थवेदनं मामनोरपरपर्यवासनं मामकाद्ममकादिनाशकं भजयोगानन्दपरमं गुरुं विश्वदेशनिकटयमन्त्रशास्त्रार्थपाठकं तमहं सदा वन्दे पद्मनाभगुरुं तदावकेशकुले जातं वेङ्कटाद्रिनिवासनं मात्रे सकोत्रसम्बोधं श्रीनिवासगुरुं भजे निरुपमगुणसन्तनित्यलक्ष्मी समेतो निखिलनिगमवेद्यो निष्ठुलो वेङ्कटेशः निजचरणसमर्चा भक्तभक्तोकरक्षी नमसतु हृदये मे शान्तिभक्तिं विदन्धन् विशुद्धविज्ञानगणः स्वरूपं विज्ञानविश्राणबद्धदीक्षम् अयानसन्देहव्रतां शरण्यं देवं हयग्रीवमहं प्रपद्ये सत्यं ज्ञानसुखस्वरूपं क्षीराब्धिमध्यस्थितं योगारूढमतिप्रसन्नवदनं पूषा सहस्रोज्ज्वलं यक्षञ्चक्रविनाशदाभिवराङ्गप्राणमत्कच्छं छत्रे भूतफलेन्द्रबिन्दुमं श्रीनृसिंहं भजे ओं सूत्राणामन्यकृतानां नेत्रं निक्षश्रीकृतं सूत्रं वैगानसम्बन्धे भगवत्कर्मसूत्रं नारायणः पिता यस्य माता चाभिहरिप्रिया भृग्वादिमुने शिष्य तस्मै श्रीविगणते नमः श्रीविगणतभ्यो नमः ओं श्रीगुरुभ्यो नमः हरिः ओं हस्तप्रक्षाल्याजन्याः केशवाय स्वाहा ओं केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः नमोदराय महादेवाय महावामनाय महादेवाय महादेवाय महावताराय महादामोदराय महादिकृष्णाय महावासुदेवाय महाप्रसन्नाय महा अनिरुद्धाय महापुरुषोत्तमाय महादक्षिणाय महानरसिंहाय मत्स्यदाय महानृष्णब्रह्मणे नमः कृष्णोपविदाचाः ये देवं बालके बालकाः तेषां योगेना ब्रह्म कर्मसमाधेतु मन्त्रस्य वृद्धिया मेरो पृष्ठति ओं भो मन्त्रस्य वृद्धिया मेरो देवी पवित्रं गुरुदासनं अस्ति जगदाधारमन्दं गुरुमापनं आसनस्वरूपमाप्तं गुरुमासाय नमः ओं भो स्वाहा महाञ्जनः नमः ओं नृत्यमन्त्रणे महेन्द्रयोजनः प्रचलितमावद्युतिरसन्तं श्रीभगवताज्ञया भगवत्रीत्यवन्दिवे भवने नृत्यमुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः देवरार्धेश्वरवराहकल्पे वैवस्वतन्मन्त्रे कलियुगे जम्बोद्वीपे भरतवर्षे भागे श्रीप्लवनामसंवत्सरे उत्तरायणे वसुन्धरतो चैत्रमासे शुभवाक्ये शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरणे शुभविजयजनविशिष्टायामस्यां ध्वजितो श्री असिधमानसगोत्रो दोषनामस्य गौतमसगोत्रस्य भोगे भजङ्गमनिरामाचरणमस्य सहकुटुम्बानां कश्यपसगोत्रस्य दुर्गफणिकुमारशर्माणां सहकुटुम्बानां कौण्डिन्यगोत्रस्य हरेन्द्रगौणां सहकुटुम्बानां श्रीगोलगोत्रस्य महिबलितं सहकुटुम्बानां उडगलगोत्रस्य लक्ष्मणां सहकुटुम्बानां ब्रह्मशिवोत्रस्य अमरदीप्नां सहकुटुम्बानां साङ्ख्यानगोत्रस्य श्रीधरनां विजयलक्ष्मीनां श्रीकान्नां अनूषाणां वर्णिकानां श्रीनाथां धनन्तीनां सहस्रां सहकुटुम्बानां सुपर्णसगोत्रस्य चित्रमूर्तीनां उत्तराषाढनक्षत्रः परिचरणां श्रीनक्षत्रः सहकुटुम्बानां गौण्डिन्यगोत्रस्य आङ्ग्रादूनां सीतानां रक्षितानां सायरक्षितानां सहकुटुम्बानां उपनयनगोत्रस्य अशोक्यादनां गोपालेनां कौशिकनां दूरन्नां सहकुटुम्बानां महादेवस्य वैष्णवेनां सहकुटुम्बानां कृष्णगोत्रस्य सौम्यनां विकासनां अभिषेकनां
सह कुटुम्बानां दक्षिण महामलिंगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुदेवनन्दस्य विज्ञानस्य गौतमनन्दस्य सह कुटुम्बानां आत्रेयजगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सह कुटुम्बानां गौतमस्य राजशेखर शर्मानन्दस्य श्रीलक्ष्मीनन्दस्य सहितं शर्मानन्दस्य प्रियांकानन्दस्य आयुष्मन्भवानन्दस्य सह कुटुम्बानां हैदराबादगोत्रस्य बापूरानन्दस्य शिवकुमारानन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकानन्दस्य विष्णुमानन्दस्य जियानन्दस्य रोहितानन्दस्य सह कुटुम्बानां पालवलगोत्रस्य वेङ्कटरमणारेड्डिनन्दस्य श्रीदेवीनन्दस्य सह कुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाचरणनन्दस्य हरिनक्षत्रमादिनन्दस्य पूर्वाचरणनक्षत्रः सह कुटुम्बानां भागवतगोत्रस्य रविचन्द्रनन्दस्य आश्लेषनक्षत्रः राम अन्ननन्दस्य विशाखानक्षत्रः सह कुटुम्बानां आत्रेयगोत्रस्य हेयमंसनक्षत्रः लक्ष्मीविद्यानस्य पुष्पानक्षत्रः लक्ष्मीदक्षिणविद्यानक्षत्रः सह कुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनीनन्दस्य सह कुटुम्बानां रामानन्दगोत्रस्य शिवशङ्कररेड्डिनन्दस्य ज्योतिनन्दस्य साईशनन्दस्य सह कुटुम्बानां सनातनगोत्रस्य किशननन्दस्य उमादेवनन्दस्य सत्यप्रकाशनन्दस्य चैतन्यानन्दस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रतापनन्दस्य लक्ष्मीनन्दस्य राघनन्दस्य हृदयेशनन्दस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य शशानन्दस्य रम्यानन्दस्य बालसुधर्वेनन्दस्य हेतुप्रश्रेणं सह कुटुम्बानां कौण्डिन्यगोत्रस्य बालकृष्णस्य तरुणहरिदासकृत्यनन्दस्य हरितिकर्तनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य पल्लवीनन्दस्य शम्भुकानन्दस्य सिद्धार्थकृतं सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीप्नन्दस्य पद्मावतीनन्दस्य वसन्तीनन्दस्य बालमहेशनन्दस्य सह कुटुम्बानां बालकुलगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्दस्य ऋषिकरेड्डिनन्दस्य सह कुटुम्बानां सनातनगोत्रस्य अशोकचरणस्य लक्ष्मीनन्दस्य संतोषमानस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियनन्दस्य स्वाधीनन्दस्य सह कुटुम्बानां सनातनगोत्रस्य अशोकचरणस्य लक्ष्मीनन्दस्य संतोषमानस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियनन्दस्य स्वाधीनन्दस्य सह कुटुम्बानां वरिष्ठमहार्षिगोत्रस्य किरणकुमारनन्दस्य प्रियांकानन्दस्य इक्षितानन्दस्य जयरामनन्दस्य सह कुटुम्बानां सारथिगोत्रस्य रमादासनन्दस्य रेणुकाजयनन्दस्य लावण्यस्य चिरञ्जनस्य सह कुटुम्बानां शिरकुणालगोत्रस्य वेणुगोपालनन्दस्य उमानन्दस्य हर्षवर्धनन्दस्य हरिवर्धनन्दस्य सह कुटुम्बानां पशुपलेडिगोत्रस्य सत्यनारायण चंद्रकड़स्य नवीन कुमार सुनीता साक्षी लक्ष्मण सह कुटुम्बानां आनन्दशिगोत्रस्य श्रीनिवासानन्दस्य मञ्जनस्य वैकृष्ण अज्ञान सह कुटुम्बानां लक्ष्मीशिगोत्रस्य निखिलनन्दस्य अनुशनस्य रियानन्दस्य सह कुटुम्बानां उत्तम्बेडिगोत्रस्य सरोजिनीबाईनस्य भाग्यनन्दस्य श्रीनन्दस्य भोजन सिद्धार्थं सहजनं सह कुटुम्बानां सोमदेवगोत्रस्य इन्द्रनन्दस्य मोहन शिवकनन्दस्य श्रुतिनन्दस्य अभिषेकं सह कुटुम्बानां अक्षरगोत्रस्य भानुशङ्करनारायणनन्दस्य अमितानारायणनन्दस्य रवीन्द्रनन्दस्य हरिकरण्य सह कुटुम्बानां शिवगोत्रस्य शङ्करानन्दस्य शैलजानन्दस्य ओंकारनन्दस्य शिवानन्दस्य सह कुटुम्बानां शिवगोत्रस्य शङ्करयानस्य पद्मावतीनन्दस्य सह कुटुम्बानां शिवगोत्रस्य गंगाधरानन्दस्य माधवानन्दस्य साईश्रीयानन्दस्य सह कुटुम्बानां चन्द्रकुलगोत्रस्य संतोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमणानन्दस्य सह कुटुम्बानां भारतोलगोत्रस्य प्रभादेवनन्दस्य साम्बशिव दीपकनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य सह कुटुम्बानां जीलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किरणनन्दस्य सह कुटुम्बानां बालकुलगोत्रस्य प्रदीपमणिनन्दस्य करुणस्य कनिकानन्दस्य सह कुटुम्बानां मिन्नालगोत्रस्य वेङ्कटसुब्बारेड्डिनन्दस्य संजीवकुमारनन्दस्य बालकोण्डरेड्डिनन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णसमेतनन्दस्य चरितानन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनानन्दस्य रेणुकानन्दस्य साहित्यक्षानन्दस्य प्रीतिनन्दस्य सह कुटुम्बानां शबरिगोत्रस्य महेशनन्दस्य विजयलक्ष्मणस्य विनयकुमारस्य दिशानन्दस्य तन्विशानन्दस्य सह कुटुम्बानां यालकुलगोत्रस्य मोहनरेड्डिनन्दस्य वाणिज्यस्य ऋषिकेशरेड्डिनन्दस्य सह कुटुम्बानां पेदलगोत्रस्य राकेशनन्दस्य सह कुटुम्बानां क्षणकुलगोत्रस्य नरेशनन्दस्य नागराणस्य मनीषनन्दस्य अर्जुनस्य मन्विष्णस्य मनमनां सह कुटुम्बानां विभ्रशट्टगोत्रस्य विकासानन्दस्य पावनस्य लक्ष्मीश्रीनन्दस्य वैभवनन्दस्य सह कुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसन्नस्य बालाजीप्रसन्नस्य कलावतीनन्दस्य सह कुटुम्बानां
వీర వెంకట సత్యనారాయణ వాయన సుజన్ వర్మణంశ లక్ష్మీ శృతినంశ అయాన్నాంశ సహకుటుంబనం వరిష్ఠగోత్రస్య వెంకట సోమరాజంశ శిల్పానంద జ్ఞానం సజ్జనం సహకుటుంబనం మలబరగోత్రస్య రవీంద్రనాథ్ రెడ్డినంశ సుబ్బారెడ్డినంశ నిహారిక రెడ్డినంశ కార్తిక రెడ్డినంశ రామ సుబ్బారెడ్డినంశ నాగలక్ష్మణం సహకుటుంబనం పందలగోత్రస్య శ్రీనివాస రెడ్డినంశ స్వాధీనంశ ఐశ్వర్యం జగన్ సిద్ధి రెడ్డి సహకుటుంబనం శ్రీగోత్రస్య శ్రీశరణం జరిగనం సౌరజనం సహకుటుంబానం కసబిశ్వత్రస్య అనునంద అభిషేకం సహకుడం కసబిశ్వత్రస్య ప్రవీణ్ కుమారానంశ ఉమాన ధృతినంశ మానసినం సహకుటుంబనం పశుపులకోత్రస్య అనునందనంశ విజయలక్ష్మణంశ చిరంజనంశ కళావతినం సహకుటుంబానం అభిషేకోత్రస్య రవికుమారంశ సుధా పూర్ణిమానంశ రుచికృష్ణంశ జాహ్నవేశన కుసుమాన సహకుడం పశుపులకోత్రస్య వెంకట రమణానంశ రజనీకృష్ణ సాహిత్యజన సహకుడం అష్టకోత్రస్య సంగీతాంశ అంకితాంశ గతికాంశ సహకుటుంబానం అడవులో తెచ్చిపెట్టినా నీవు లక్ష్మీ కుమార్ సతీశన్ దుర్గా లలితనం సహకుటుంబానం చదువు కూతురు పడతలేమంటున్నారు కదా శ్రవణాలవదస్య నరసింహాయనంద కృపానంద మనుషన్యంద కృష్ణానంద జగనంద సహకుటుంబానం పురసలగోత్రస్య అభిషేకంశ రేణుకానంద చైతన్యంశ జయానంద సహకుటుంబానంగోత్రస్య దశరథానంద ఇంద్రకణస నాగేశంశ అర్చనానంద కృతిక ఈశాన్యనంద మహితన సహకుటుంబానం తాపేలగోత్రస్య వెంకట రమణంశ జామినంశ లోకేశ్వరి మహన్ జయేశ్వరమణం సహకుటుంబానం వదర్శగోత్రస్య భక్తుశరణంశ ఉమానంద వినాయకాన్ సహకుడం గురుమిల్లగోత్రస్య పరశురామడినంశ సంగీతాన్ సాయి సంగం శ్రీనం సహకుటుంబానం శివగోత్రస్య సదానంద సుగతాంత శాంతి గీతాంత విఘ్నేశ్వరణ సహకుటుంబానం హరిశట్లగోత్రస్య ప్రవీణ్ కుమార్ రాణి ధృతగిరి కేతన్ వెంకటాచలం కీర్తనం సహకం శ్రీనివాసంత మల్లేశం వసంతం సహకం మార్కండేవదస్య ఏకాదశ మహేశం సాక్షితం సారసం సహకుటుంబానం పసుపనేని గోత్రస్య అశోక్ కుమార్ శారదంశ హరీశంశ విక్రమంశ బియ్యం సహకుటుంబానం కాండలో గోత్రస్య బాలకృష్ణంత మదన సింగం జయశంత మేషం దేవాంశ సహకుటుంబానం వడగోత్ర సత్యాది జీవంశ పడికుమాంశ శ్రీవంశ నిష్కలంశ అర్జునంశ పార్థసర్జనంశ పద్మశ్వేతాంశ శ్రీరామం శాపం గోకర్ణగోత్రస్య దయానందనంశ వరక్షంశ వాణిసింహంశ నాగరేణ సహకుటుంబానం మూలమానగోత్రస్య రోషన్నందిస్య ఇందునందిశ అక్షితంశ నిష్కలం సహకుటుంబానం కన్నుగులగోత్రస్య సాయికిరణంశ ప్రతిభంశ శివం సహకుటుంబానం పౌష్యమల విశ్వత్రస్య సాయిబాబాంశ విజయవర్ధనశ యశ్వంతి హేమంశ కృష్ణంశ సహకుటుంబానం అనంతగురుగోత్రస్య రాజలింగనంశ చంద్రకృష్ణ కృష్ణంశ సంగీతంశ అనిలింగంశ సత్యానందిస్య హరిశరణంశ వర్ణంశ ఈశ్వరీశ్వరంశ శ్రీమన్ నారాయణ సహకుటుంబానం జానగోత్రస్య శ్రీకారామానుష మయంశ నాగసుర చైతన్యం సహకుటుంబానం శుక్రగోత్రస్య వెంకట నాగసురేశంశ ప్రభాయం సాయిశాంశ లక్ష్మీ నాశనం సహకుటుంబం పేరుబలగోత్రస్య వెంకటేశ్వర సైతం చైతన్యం సహకుటుంబానం భావన్యగోత్రస్య రమణ సత్యం సహకుటుంబ అభవనగోత్రస్య అంతరిక్షంత నివదన సహకుటుంబానం మొరకలగోత్రస్య కృష్ణానంద రజనీ అతని కుమార్ సాయికుమార్ సాయి వైష్ణవ సుబ్రహ్మణ్య రాజలక్ష్మి సహకుటుంబానం జలరాజగోత్రస్య శంకరానంద శోభానంశ శివకుమార్ రాధికంశ గాయకంశ మహేష్ శ్రీయన సహకుటుంబానం మాదండగోత్రస్య భాస్కరాంశ లక్ష్మీ నిగమ కృష్ణ సహకుటుంబం ఫలపడగోత్రస్య కృష్ణ యజ్ఞంశ ఉమాన్ సాయికలంశ సహకుటుంబానం ముఖ్యమగోత్రస్య శరత్ చంద్రయజ్ఞంశ సుఖ్యంశ భగవాన్ యజ్ఞంశ శోభన సహకుటుంబం కుందనగోత్రస్య హర్షవర్ధన్ మనిషి సింహాజ్ఞ సుందర సహకుటుంబానం
कीर्तिकिनोलपत्रस्य शरत्सुनीलसुत्यांश भगवान् सर्वगुणमनं बुद्धनोलपत्रस्य हर्षवर्धनिधिनन्दस्य मणिशंस नरसिंहाण्डनं उपधनबलपत्रस्य वरप्रसादनन्दस्य नागराणीनन्दस्य विकासनन्दस्य विनयनं ठाकुरमनं मूलबलपत्रस्य नवीनकुमारन्दस्य विचितनं ठाकुरमं चन्द्रपालपत्रस्य हरिप्रसाद रेड्डिनन्दस्य ज्योतिनन्दस्य यतेन्द्रप्रसाद रेड्डिनन्दस्य विनीतप्रसाद रेड्डिनन्दस्य ठाकुरमनं नागरपत्रस्य भावमूर्तिनं शरणनक्षत्रं शस्त्रनक्षत्रं रविकुमारस्य स्वाधीनक्षत्रं ठाकुरं नागेश्वरपत्रस्य मोहनस्य नक्षत्रं साहित्यं शस्त्रनक्षत्रं ठाकुरमं महिपालपत्रस्य वेंकटरामयस्य देशनक्षत्रं कल्याणस्य प्रणसनक्षत्रं ठाकुरं नागेश्वरपत्रस्य हर्षणस्य कृतिकनक्षत्रं तेषुणं देशनक्षत्रं मायानं शस्त्रनक्षत्रं ठाकुरं मानं पद्मदेवपत्रस्य सायनाथस्य मानं साक्षात् ठाकुरं मानं भारद्वाजपत्रस्य कथं बालं सुन्दरं सैषं भाषिकं कार्तिकरं ठाकुरं अश्वन्ध ब्रह्मंशपत्रस्य नागराजनस्य श्रीधरस्य शिवकुमारस्य आकांक्षं ठाकुरं कौण्डिन्यपत्रस्य जयरामगौडस्य राजेन्द्र अरुणकुमारस्य निखिलस्य हर्षवर्धनस्य ठाकुरं कौण्डिन्यपत्रस्य नृसिंहगौडस्य राजेन्द्रस्य जयरामपत्रस्य ठाकुरमारणपत्रस्य शंकरसत्यनारायणस्य जयकुमार निवेशनस्य प्रगतिः सुधाकांस्य राज्यस्य देशस्य राज्यस्य महाराष्ट्र ठाकुरं कौण्डिन्यपत्रस्य वासवनस्य कलंस्य गणेशस्य ठाकुरमार्गस्य शिवमन्दिरस्य दक्षिणस्य पादशासनस्य रुक्मिणीसाहित्यस्य ठाकुरं सर्वनालपत्रस्य वेंकटरेड्डिनस्य बल्यानस्य विनयरेड्डिनस्य विकासरेड्डिनस्य ठाकुरं गुरुनाथपत्रस्य कोटेश्वरस्य शिवमस्य वेंकटरायस्य सच्चिदानंद ठाकुरं ऐटेनपत्रस्य संतोषकुमारस्य ज्ञानी संपत्कुमारस्य प्रियांकांस्य दिव्या कृष्णकेन्द्र ताराबाई ठाकुरं गार्गीपत्रस्य संध्या रानीनंदस्य रवीनंदस्य भास्करस्य ठाकुरं वेंकटपत्रस्य गोपनांदस्य प्रियांकांस्य ठाकुरं नागलपत्रस्य रामनस्य राणे ठाकुरं मौद्गलपत्रस्य शेषेन्द्र जयदेवस्य भगवत ठाकुरं कौशलपत्रस्य संजय बयानस्य सोनियाबाई मुनिबाई निकलस्य ठाकुरं गौतमपत्रस्य अनन्तरामनामस्य इंदिरादेवनामस्य साई आदित्यनामस्य लक्ष्मी आदित्यनामस्य ठाकुरं मुनिकुलपत्रस्य ईश्वरानंद चतुर्थ ज्ञानी ज्योतिर्गम निरीक्षण ठाकुरं कौण्डिन्यपत्रस्य राजतनन्दस्य वेंकटेश्वरस्य मन्दिरस्य लक्ष्मीप्रसन्नस्य ठाकुरं हैदपालपत्रस्य यादव चित्तनस्य श्रीधरं श्रीधरस्य ठाकुरं किशनन्दस्य सुधीरकं ठाकुरं विकलपत्रस्य नागवेंकटसंगीतस्य वंकनस्य ज्ञानस्य मंदभूति वेंकटरामस्य श्यामशास्त्री श्याम ठाकुरं नागेन्द्र महाराष्ट्रस्य अजित कुमार नामस्य महेशनस्य रेणुकानस्य जीवनस्य द्रोणस्य गौतम ठाकुरं रामनिपत्रस्य कंपेक्षस्य मलयस्य रामन ठाकुरं भट्टनिपत्रस्य सुब्बानन्दस्य वेंकटरामानन्दस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरजयनन्दस्य सुधारणीनन्दस्य श्रीवैष्णवनन्दस्य ठाकुरं गौतमपत्रस्य फणिकुमारनन्दस्य सौजन्यस्य वेंकटनागेश्वरस्य ठाकुरं नारायणपत्रस्य फणिदानन्दस्य श्रीश्वरनन्दस्य वेंकटश्रीकानन्द ठाकुरं आंध्रपत्रस्य रतनं ठाकुरं देवकैलासस्य जगन्मोहनानन्द ठाकुरं इंद्रे भगवदाग्नेहोत्तीर्थं दशसंयन्त्रे देवी भोजनदेवता पूजां च करिष्ये ध्यानम् लक्ष्मी क्षीरसमुद्रनादनयान्द्रगङ्गाधामेश्वरीं दासेभ्युर्लं श्रीमनितां भोगैर्देवाङ्कुरां श्रीमन्मण्टकटाक्षलब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बेन्द्रहियां वन्दे कुन्दप्रियां श्रीमात्र नमः ध्यायामि ज्ञानन्दमर्पयामि आवाहयामि सिंहासनादम् अखिलान्दमर्पयामि पादयोः वाद्यनमर्पयामि हस्तयोः अर्घ्यमर्पयामि श्रीमात्रे नमः मुखे शुद्ध आसन समर्पयामि श्रीमात्रे शुद्धोदकसंशुद्ध आसन समर्पयामि श्रीमात्रे नमः वस्त्रे भावयामि वस्त्रेकमात्रं पुष्पाणि समर्पयामि श्रीमात्रे नमः अन्नं भावय अन्नं धारयामि समर्पयामि आयते बलायने दोर्वारोहं दर्शने राष्ट्रपुंजिका समुद्रशिवाय श्रीमात्रे नमः
वेदं परमं पवित्रं पुरावदेव्य सहगं रस्तात् आयुष्यमभ्यं प्रतिमतिशुभ्रं विघ्नमविदं परमश्रीधां श्रीमातेन विघ्नविदार्थम् अखिलान्नमर्पयामि ओं श्रीमाते नमः अलङ्करणार्थं पुष्पाणि समर्पयामि ओं श्रीमाते नमः नानाविध परिमलपत्रपुष्पपूजा कुङ्कुमार्चनं करिष्ये ओं हिरण्यवर्णां हरिणीं सुवर्णरस्रां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावः आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं मुण्डेयं गामस्वं गुरुजानहम् अश्वपूर्वान्नदमध्यामह्यनादप्रबोधिनीं श्रियं देवीमुपष्टये श्रीरमादेवी सदा हंसोऽस्फुरमेण्यप्राकारामाद्रान्दरन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिहोपह्वये श्रियम् प्रभासाम्यदागरद्यन्त्यं लोके देवदुष्टामुदारां तां पद्मिनीमेन्द्रणमहं प्रपद्ये लक्ष्मीर्मेण सदां दाम्ने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोरबिल्वः तस्य फलानि तपसानुदन्तु मायान्तराया च बाह्या अलक्ष्मीः उपैतुमान् देवतगः कीर्तिस्तमुनिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे उत्तिभाषामलां ज्येष्ठामलक्ष्मीर्नादयाम्यहम् अभोजमनमद्भिं च सर्वाण्यसदने गृहात् अण्डद्वारान्दरादृशां मुख्यपष्टाङ्गरीशने ईश्वरीं सर्वभूतानां तामिहोपक्ष्ये श्रियम् श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनदग्राममाबोधं भजसत्यमधीमहे असूनां रूपमन्नः समये श्रीश्रियदाङ्गः कर्दमेन प्रजा भूतमैशं भवगर्दमाम् इयं वासेने कुले मातरं वर्धमायणे आवश्यन्तु स्निग्धाञ्जिक्रीडल् मे गृहे अदेवीं मातरं श्रियं वास्यामे कुले आर्द्रां यक्करिणीं नित्यं वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां विष्करिणीं विष्णुं बलां वर्धमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तमावः तां आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् इन्द्रियं पुरुषानहं यशदः प्रियदो भूत्वा जुहुयाराजमन्नः श्रियः पञ्चजगत्पञ्चस्त्रीकामस्तदञ्जलेषु आनन्दः कर्तमस्तेवदेश्येदैति विश्वतः अजयस्ते त्रयः पुत्रा श्रियन्ति देवी देवताः पद्मासने पद्मऊर्वो पद्माक्षी पद्मसम्भवे पद्मारसपद्माक्षी नरवृक्षं लभाम्यहम् अश्वदैरगोदैरनदायी महादने शरण्यर्षदां देवी सर्वकामागसिद्धये मित्रभूत्सदनन्दान्यं मत्सस्वादा विगोरदं गजानामवधिमाता यश्वन्तं करोतु मां चन्द्रावां लक्ष्मीनिधानां सूर्यावां श्रियमेश्वरीं इन्द्रसूर्याग्निधर्वां श्रीमहालक्ष्मीमुपास्महे धामग्निर्धनं वायुर्धनं सूर्योधनं वधुं धनमिन्द्रो बृहस्पतिर्वन्नं नमस्ते प्रयते यशमं विपसामं विमद्रुद्रः स्वमन्थनस्य स्वामिनोमः स्वामिनि मक्रोदनशमाश्चर्यर्नलोको नाशुभामति वञ्चितपन्यानां भक्तानां श्रीदोत्तञ्जपेच्छद मरकन्तुते विवावरिजो अप्रस्तविद्युतः दोहं द्वय सर्ववेदान्यवत्रं हद्विजोरे पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये मन्मनाय दाक्षि विश्वप्रिये विष्णुमनोनकोले पुष्पादपद्मं वैदिन्द्रस्वां यादा पद्माधनस्तादुपलघटितटी पद्मगत्राय दाक्षि वीरावर्तना विष्णुनभरणदिता सन्तरोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगजितैः स्नापिता हेमकुम्भैः नित्यं स पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रदातनयां नीरङ्गदानेश्वरीं यासीभूतसमस्तदेवपनितां लोकैकदीपाङ्कुरां श्रीमन्मन्तकटाक्षलक्षविवाकृह्णेन्द्राङ्गायनां तां त्रैलोककुटुम्बिनेन्द्रहितां वन्दे मुकुन्दप्रियां विद्यलक्ष्मीर्मोक्षलक्ष्मीर्यलक्ष्मीधरस्वती श्रीलक्ष्मीर्लक्ष्मीश्चापसन्नामधर्वदा राङ्गशोभागमभीतमुद्रान्तरेर्वन्ते स्वाहास्तां बालाजगोरिप्रतिभान्येत्रां वरङ्गीसयन्तां रमण्डलमाङ्गल्ये श्री सर्वादिशालिके शरण्ये त्र्यम्बके देवी नारायणमस्ते
महादेवे च विद्महे विष्णुपत्न्यै तन्नो लक्ष्मी प्रचोदयात्। श्रीमात्रे महानाविद परिमलपत्रपुष्पपूजां कुङ्कुमार्चनं समर्पयामि धूपम्। श्रीमात्रे नमः मङ्गलनीराजनम्। ओम राजाधिराजाय प्रथये दाहिने नमो वयं वै श्रवणाय कुर्महे समेकामाय मह्यं कर्मेश्वर वै श्रवणदात् वैराय वै श्रवणाय महाराजाय नमः। ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरो नमः। ओं तत्सरदिवोदययुगायां विष्णुमोदिरो ओं यज्ञस्तं महत्कास्तं इन्द्रस्तं रुद्रस्तं विष्णुस्तं ब्रह्मस्तं ददावदे तदा ज्योतिरसमृतं ब्रह्मभूर्भुवस्वरं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ईशानसर्वविद्यानामीश्वरसर्वभूतानां ब्रह्मादिपदे ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु तदा शिवोम्। हम वेदोत्पाद्य मंत्रपुष्पं समर्पयामि। दक्षिणानारायणकान्त बापानि जन्मान्ददानि च दानं दक्षिण देव दक्षिणं पदे पदे बापो अम्बा कर्माहं बापा हस्तपाप संवादरायणाय यादेव शरणाय कुलानिदान शरणं नास्ति त्वमेव शरणं तस्मात् कारणं रक्षकस्य आवाहि देवता। दक्षिणनमस्कार शास्त्रांग नमस्कार अवला नमस्कार पूजां समर्पयामि। मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरेश्वर रमयादे वापरि भुवनं श्रीन्याद्यावाहनाय षोडशोपचार पूजां कुङ्कुमार्चनं समर्पयामि।